अथ सप्तदशोऽध्यायः। अर्जुन उवाच, ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्णा सत्त्वमापो रजस्तमः। श्री भगवान् उवाच, त्रिविधा भवति श्रद्धा, देवीनां सा स्वभावजा, सात्विकी राजसी चैव, तामसी चेति तां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत, श्रद्धामयोऽयं पुरुषो यो यच्छद्धः स एव सदा। यजन्ते सात्विकाः देवान् यक्षरक्षांसि राजसाः, प्रेतान् भूतगणांश्च ये यजन्ते तामसा जना। अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः, दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः, कर्षयन्तः शरीरस्थं भूतग्रामम् अचेतसः, मां चैवान्तः शरीरस्थं तां विद्धि आसुरनिश्चया। आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः, यज्ञः तपः तथा दानम्, तेषां भेदमिमं शृणु। सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः, रस्याः स्निग्धाः स्थिराः हृद्याः
आहाराः सात्विकप्रियाः। कट्वं ललवणात्युष्ण तीक्ष्णरूक्षविदाहिनः आकाराः राजसस्येष्टाः दुःखशोकामयप्रदाः। यातयामं गतदसं ऊतिपर्योषितं च यत् उच्छिष्टमपि चामेद्यं भोजनं तामसप्रियम्। अफलाकांक्षिभिः यज्ञो विधिदृष्टो ययिज्यते यश्चौव्यमेवेति मनः समाधाय स सात्विकः। संध्याय तु फलम् दम्भार्थमपि चैवयत् इज्यते भरतश्रेष्ठ तं यज्ञं विद्धि राजसम्। विधिहीनम् असृष्टान्नम् मन्त्रहीनम् अदक्षिणम् श्रद्धाविरहितम् यज्ञम् तामसम् परिचक्षते। गुरुप्राज्ञपूजनम् शौचम् आर्जवम् ब्रह्मचर्यम् अहिंसा च शारीरम् तप उच्यते। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनो चैव वाङ्मयं तप उच्यते।
प्रसादः सौम्यत्वम् मौनम् आत्मविनिग्रहः भावसंशुद्धिः इत्येतत् तपो मानसम् उच्यते श्रद्धया परया तप्तं तपः तत्त्रिविधं नरैः अपराकांक्षिभिः युक्तैः सात्विकं परिचक्षते सत्कार मान पूजार्थम् तपो दम्भेन जैवयत् क्रियते तदिह प्रोक्तम् राजसं चलम् अध्रुवम् मूढग्रागेण आत्मनो यत्पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसम् उदाहृतम् दातव्यम् इति यत्तानम् दीयते अनुपकारिणे देशे काले च पात्रे च तद्दानम् सात्विकम् स्मृतम् यत्तु प्रत्युपकारार्थम् फलम् उद्दिश्य वा पुनः दीयते च परिकृष्टम् तद्दानम् राजसं स्मृतम् काले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतम् अवज्ञातम् तत्तामसम् उदाहृतम् ॐ तत्सदिति निर्देशो ब्रह्मणस्त्रिविधस्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा
तस्मादोमित्युदाकृत्य यज्ञदानतपक्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनाम्। तदिति अनभिसन्धाय फलं यज्ञतपक्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः। सद्भावे साधुभावे च सदिति एतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सच्छब्दः पार्थ युज्यते यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते कर्म चैव तदधियम् सदित्येवाभिधीयते। अश्रद्धया हुतं दत्तं तपः तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्य नो विह। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रय विभागयोगो नाम सप्तदशोऽध्यायः।